श्रीहरे नमः। श्रीहरे नमः। अथ प्रथमोऽध्यायः। राजोवाच कथितोऽंशविस्तारो भवता सोमसूर्ययोः राज्ञां चोभयवंश्यानां चरितं परमाद्भुतं। कथितोऽंशविस्तारो भवता सोमसूर्ययोः राज्ञां चोभयवंश्यानां चरितं परमाद्भुतं। यदोषधर्मशीलस्य नितरां मुनिसत्तम तत्रांशेनावतीर्णस्य विष्णोर्वीर्यानिशंसनः। अवतीर्यदोरंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तरात्। निवृत्ततर्षैरुपगीयमानात् भौषधाच्छोत्रमनोभिरामात् क उत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात्। पितामहा मे समरे मरञ्जयैः देवव्रताद्यादिरथैस्तिमिङ्गलैः दुरत्यं कौरवसैन्यसागरं कृत्वा तरन्वत्सपदं स्म यत्प्लवाः। द्रौण्यस्त्रविपृष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां जुगोपकुक्षिङ्गत आत्तचक्रो मातुश्च मे यश्चरणं गदायाः। वीर्याणि तस्याखिलदेहभाजाम् अन्तर्बहिः पूरुषकालरूपैः प्रयच्छतो मृत्युमुतामृतं च माया मनुष्यस्य वदस्व विद्वन्। रोहिण्यास्तनयप्रोक्तो रामः सङ्कर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना। कस्मान् मुकुन्दो भगवान् पितुर्गेहाग्रजङ्गतः क्व वासं ज्ञातभिः सार्धं कृतवान् सात्वतां पतिः। व्रजे वसन् किमकरोत् मधुपुर्याञ्च केशवः भ्रातरं चावधीत् कंसं मातुरतादर्हनं। देहं मानुषमाश्रित्य कतिवर्षाणि वृष्टिभिः यदुपुर्यां सहावासीत् पत्न्यः कत्यभवन् प्रभोः। एतदन्यच्च सर्वं मे मुने कृष्णविचेष्टितं वक्तुमर्हसि सर्वज्ञ श्रद्दधानाय विस्तृतं। नैषादि दुस्सहा शृण्मां त्यक्तोदमपि बाधते पिबन्तं त्वन्मुखाम्भोज च्युतं हरिकथामृतं। सूत उवाच एवं निशम्य भृगुनन्दन साधुवादं वैयासगी स भगवानत विष्णुरातं प्रत्यक्ष कृष्णचरितं करिकल्मषग्नं व्याहर्तुमारभत भागवत प्रधानः। श्रीशुक उवाच सम्यग् व्यवस्थिता बुद्धिः तव राजर्षि सत्तम वासुदेव कथायान्ते यज्जाता नैष्टिकी रतिः। वासुदेव कदा प्रश्नः पुरुषान् स्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोत्रंस् तत्पादसलिलं यथा। भूमिर्दृप्तनृपव्याज दैत्यानीकशतायुतैः आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययौ। गौर्भूत्वा शुभगी खन्ना क्रन्दन्ती करुणं विभोः उपस्थितान्तिके तस्मै व्यसनं स्वमवोचत। ब्रह्मा तदुपधार्याथ सह देवैस्तया सह जगाम स त्रिणयनः तीरं क्षीरपयोनिधेः। तत्र गत्वा जगन्नाथं देवदेवं वृषाकपिं पुरुषं पुरुषसूक्तेन उपतस्थे समाहितः। गिरं समादौ गगने समीरितां निशम्य वेदास्त्रिदशानुवाचः। गां पौरुषीं मे शृण्वतामराः पुनः विधीयतामाशु तथैव माचिरम्। पुरैव पुंसावधृतो धराज्वरो भवद्भिरंशैर्यदुषूपजन्यतां स यावदुर्व्याभरमीश्वरेश्वरः स्वकालशक्त्या क्षपयंश्चरेद् भुवि। वसुदेवगृहे साक्षात् भगवान् पुरुषः परः जनिष्यते तत्प्रियार्थं सम्भवन्तु सुरस्त्रियः। वासुदेवकलानन्तः सहस्रवदनस्वराट् अग्रतो भविता देवो हरेः प्रियचिकीर्षया। विष्णोर्माया भगवती येया सम्मोहितं जगत् आदिष्टा प्रभुनांशेन कार्याते सम्भविष्यति। श्रीशुक उवाच इत्यादिश्यामरगणान् प्रजापतिर्विभुः आश्वास्य च महीं गीर्भिः स्वधां परं ययौ। शूरसेनो यदुपतिः मधुरामावसन् पुरीं माथुरान् शूरसेनांश्च विषयान् बुभुजे पुरा। राजधानी ततस्साभूत् सर्वयादव भूभुजां मथुरा भगवान् यत्र नित्यं सन्निहितो हरिः। तस्यां तु कर्हिजिच्छौरिः वसुदेवकृतोद्वहः देवक्या सूर्या सार्धं प्रयाणे रथमारुहत। उग्रसेन सुतकंसः स्वसुप्रियचिकीर्षया रश्मीन् हयानां जग्राह रौक्मै रथशतैर्वृतः। चतुश्शतं पारिबर्हं गजानां हेममालिनाम् अश्वानामयुतं सार्धं रथानां च त्रिषट्शतं। दासीनां सुकुमारीणां द्वेशते समलङ्कृते दुहित्रे देवकः प्रादात् याने दुहितृवत्सलः। शङ्खतूर्यमृदङ्गाश्च नेदुर्दुन्दुभयः समं प्रयाणप्रक्रमे तावत् वरवध्वोः सुमङ्गलं। पतिप्रग्रहिणं कंसम् आभाष्याः शरीरवाक् अस्या स्वामष्टमो गर्भो हन्तायां वहते बुध। इत्युक्तस्य खलपापो भोजां कुलवांसनः
भगिनीं हन्तुमारब्धः खड्गपाणिकजे गृहीत तं जुगुप्सितकर्माणं निशंसं निरपत्रपं वसुदेवो महाभाग उवाच परिसान्त्वयन् वसुदेवोवाच श्लाघनीयगुणशूरैर्भवान् भो यशस्करः स कथं भगिनीं हन्यात् स्त्रियमुद्वाह पर्वणि मृत्युर्जन्मतां वीर देहेन सह जायते अद्य वाप्यशतान्ते वा मृत्युर्वै प्राणिनां ध्रुवः देहे पञ्चत्वमापन्ने देहि कर्मानुगो वशः देहान्तरमनुप्राप्य प्राक्तनं त्यजते वपुः प्रजन्सिष्ठन् पदैकेन यथैवैकेन गच्छति यथा तृणजलूकैवं देहि कर्मगतिं गतः स्वप्ने यथा पश्यति देहमीदृशं मनोरथेनाभिनिविष्टचेतनः दृष्टश्रुताभ्यां मनसानुचिन्तयन् प्रपद्यते तत्किमपि ह्यपस्मृतिः यतो यतो धावति दैवचोदितं मनोविकारात्मकमापपञ्चसु गुणेषु मायारचितेषु देह्यसौ प्रपद्यमानः सह तेन जायते ज्योतिर्यथैवोदक पार्थिवेश्वरः समीरवेगानुगतं विभाव्यते एवं स्वमायारचितेष्वसौ पुमान् गुणेषु रागानुगतो विमुह्यति तस्मान्न कस्यचित् द्रोहम् आचरेत् स तथाविधः आत्मक्षेममन्विच्छन् द्रोग्धुर्वै परतो भयम् एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नार्हसि कल्याणीम् इमां त्वं दीनवत्सलः श्रीशुक उवाच एवं स सामभिर्भेदैः बोध्यमानोऽपि दारुणः न न्यवर्तत कौरव्य पुरुषादाननुव्रतः निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानकदुन्दुभिः प्राप्तुं कालं प्रतिव्योढुम् इदं तत्रान्वपद्यत मृत्युर्बुद्धिमता पोह्यो यावत् बुद्धिबलोदयं यद्यसौ न निवर्तेत नापराधोऽस्ति देहिनः प्रदाय मृत्यवे पुत्रान् मोचे कृपणान्मिमां सुतामे यदि जायेरन् मृत्युर्वा न म्रियेत चेत् विपर्यो वा किं न स्यात् गतिर्धातुर्दुरत्यया उपस्थितो निवर्तेत निवृत्तः पुनरापतेत् आज्ञेर्यथादारुवियोगयोगयोः अदृश्यतो अन्यन्न निमित्तमस्ति एवं हि जन्तोरपि दुर्विभाव्यः शरीरसंयोगवियोगहेतुः एवं विमृश्यतं पापं यावदात्मनिदर्शनं पूजयामास वैशौरिः बहुमानपुरस्सरं प्रसन्नवदनां भोजो निशंसं निरपत्रपं मनसा दूयमानेन विहसन् इदमब्रवीत् वसुदेव उवाच न ह्यस्यासि भयं सौम्य यद्वागाः शरीरिणि पुत्रान् समर्पयिष्ये यदस्ते भयमुत्थितं श्रीशुक उवाच स्वसुर्वधान् निववृते कंसस्तद्वाक्यसारवत् वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशत् गृहाम् अथ कालोपावृत्ते देवकी सर्वदेवता पुत्रान् पशुषुवे चाष्टौ कन्यान् चैवानुवत्सरं कीर्तिमन्त्रं प्रथमजं कंसायानकदुन्दुभिः अर्पयामास कृच्छ्रेण सोनताद् अतिविह्वलः किं दुस्सहं नु साधूनां विदुषां किमपेक्षितं किम कार्यं कदर्यानां दुस्सजं किं धृतात्मनां दृष्ट्वा समत्वं तच्छौरेः सत्ये चैव व्यवस्थितिं कंसस्तुष्टमना राजन् प्रहसन्निदमब्रवीत् प्रतियातु कुमारोऽयं न ह्यस्मादस्ति मे भयम् अष्टमाद् युवयोर्गर्भान् मृत्युर्मे विहितः किल तदेति सुतमादाय ययावानकदुन्दुभिः नाभ्यरन्त तद्वाक्यम् असतो वेदितात्मनः नन्दाद्या ये व्रजे गोपा याश्चामीषां च योषितः वृषयो वसुदेवाद्या देवक्यादायदुस्त्रियः सर्वे वै देवता प्राया उभयोरपि भारत ज्ञातयो बन्धुसुहृदो ये च कंसमनुव्रताः एतत् कंसाय भगवान् शशंसाभ्येत्य नारदः भूमेर्भारायमानानां दैत्यानां च वधोद्यमम् ऋषिर्विनिर्गमे कंसो यदोन्मत्वा सुरानिति देवक्या गर्भसम्भूतं विष्णुं च स्ववदं प्रति देवकीं वसुदेवं च निगृह्य निगडैर्गृहे जातमहन् पुत्रं तयोरजनशङ्कया मातरं पितरं भ्रातॄन् सर्वान् च सुहृदस्तथा घ्नन्ति ह्यसुत्रिपो लुब्धा राजानं प्रायशो भवे आत्मानमिह संजातं जान् प्राग् विष्णुनाहतं महासुरं कालनेमं यद्भिः स व्यरुध्यत उग्रसेनं च पितरं यदु भोजान्धकाधिपं स्वयं निगृह्य बुभुजे शूरसेनान् महाबलः। श्रीहरये नमः।
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वाते श्रीकृष्णजन्मोपक्रमे प्रथमोऽध्यायः।